हरिः ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य पञ्चविंशतितमं दिनम्। द्वितीयाध्यायस्य एकविंशतितमः श्लोकः। वेदाविनाशिनं नित्यं व्ययेनम् अजम् अव्ययम् कथं सत्पुरुषः पार्थ तं घातयति हन्तिकम्। तत्र पदच्छेदः। वेद अविनाशिनं नित्यं यः एनम् अजम् अव्ययम् कथं सः पुरुषः पार्थ कं घातयति हन्ति कम्। अत्र अन्वयं पश्यामश्चेत् ततः परं पदपरिचयं पश्यामः एकवारम्। अत्र वेद इत्येतद् विद्धातोः लट्लकाररूपम्। अत्र यः वेद यः जानाति इत्यस्मिन् अर्थे अत्र वेदशब्दः। अत्र अविनाशिनम् अत्र द्विधा तत्र उत्पत्तिः शक्यते। अत्र विनाशः अस्य नास्ति अत्र अस्य अस्ति इति विनाशिन्, पुनः न विनाशिन् इति अविनाशिन्, पुनः तम् इति अविनाशिनम् इत्यपि शक्यते। अथवा अविनाशः विनाशः न विनाशः इति अविनाशः, अविनाशः अस्य नास्ति इति अविनाशिन्, पुनः तम् इति अविनाशिनम् इत्यपि शक्यते। अतः पुनः अविनाशिनम् इत्युक्ते विनाशरहितम् इति अर्थः। पुनः नित्यं नित्यः तस्य द्वितीया। एनम् एतम् इति अर्थः। अजं द्वितीयाविभक्ति अजः इत्यस्य द्वितीयाविभक्तिरूपम्। अव्ययं पुनः द्वितीयाविभक्तिरूपं तस्य विशेषणं। कथं सः पुरुषः पार्थ कं घातयति। अत्र घातयति इत्येतत् हन् धातोः निचीकृत्य लटिरूपं घातयति इति। सो हननं कारयति इति घातयति। पुनः हन्ति साक्षात् लट्लकाररूपम् अनिच्रूपम्। अग्रे अन्वयं पश्यामश्चेत् हे पार्थ यः वेद यः जानाति, किं जानाति अथवा कं जानाति, एनम् अविनाशिनं नित्यम् अजम् अव्ययम् च इति यः जानाति। One who knows this as Avinashi and Nitya and Aja and Avyaya. One who knows this as these things. Saha Purushaha Kam Katham Ghatayati Kam Katham Hanti. So how that person can kill somebody, or how that person can make somebody to kill. So अत्र येन अविनाशिनम् एतद् अवगम्यते, अत्र विनाशरहितम्. So we have seen it multiple times in the previous shlokas. And nityam, ayam avinashi, ayam nityah. Ayam nityah अत्र पूर्वस्मिन् श्लोके एव अस्माभिः दृष्टम्. अत्र नाशरहितः तदेव अर्थः। अत्रापि अविनाशः अथवा नित्यः उभयत्रापि समानः अर्थः। अत्र नित्यः इत्यनेन त्रिषु कालेषु अपि अस्ति इत्यपि अर्थः तत्र गम्यते। पुनः अजः न जायते इति अजः। पुनः अव्ययम् अत्र तस्य विकारः न भवति इति अव्ययम्. So one which does not take birth, one which does not die, or which does not change. Okay, one who knows this as Atma, or Atma as these things, Saha Purushaha, that person, how can he kill somebody? How can he make somebody to kill? So सरलः अर्थः एव, अत्र विषयः न कोऽपि विद्यते. अत्र विषयः अग्रे पश्यामः चेत् अत्र पुरुषशब्देन कः उच्यते इति चेत् अत्र यः एतत् जानाति सः वस्तुतः ज्ञानी भवति. अत्र पुरुषशब्देन ज्ञानी इति अत्र गम्यते. अत्र सः ज्ञानी कथं घातयति कथं हन्ति इति तत्र भावः.
अत्र पुनः ज्ञानी इति कथम् उच्यते यतः ज्ञानी जानाति यत् आत्मा एतादृशः वर्तते इति ज्ञानी सः जानाति, अतः एव सः ज्ञानी इति उच्यते। पुनः ज्ञानिनः सर्वदा आत्मनिष्ठत्वम् अस्ति इति कारणेन ज्ञानिद्वारा यद् अत्र उच्यते तद् आत्मनः अपि भवति इति ज्ञातव्यम्। सो हियर् एबल टु अंडरस्टैंड दिस। सो अत्र साक्षात् यः ज्ञानी आत्मा एतादृशः इति जानाति सः ज्ञानी न हन्ति न घातयति इति अत्र उच्यते। अत्र कं कथं घातयति कं कथं हन्ति इत्यनेन तत्र कं कथम् एतद् यद्यपि प्रश्नपदं वर्तते तथापि तद् आक्षेपार्थे वर्तते इति कारणेन तत्र विरुद्धार्थः एव स्वीकरणीयः। अतः सः पुरुषः न घातयति न हन्ति इति तत्र भावः। अत्र पुरुषः कः? अत्र ज्ञानी एव पुरुषः। अत्र ज्ञानी इति किमर्थं सः ज्ञानी भवति? आत्मा एतादृशः वर्तते इति जानाति, अतः सः ज्ञानी। तादृश ज्ञानी न घातयति न हन्ति। अत्र हननक्रियां स्वीकृत्य अत्र उच्यते, परन्तु हननक्रिया तु उदाहरणत्वेनैव उच्यते। अतः सर्वाणि कार्याणि एतादृशानि एव भवन्ति इति स्वीकरणीयम्। अतः सः ज्ञानी न घातयति नाम न कारयति, सः ज्ञानी न हन्ति नाम न करोति। अतः सः ज्ञानी न कारयति न करोति। सो न करोति नाम अकर्ता, न कारयति नाम अकारयत। अतः सः ज्ञानी अकारयत अकर्ता अकारयत इति तत्र तात्पर्यम्। अत्र ज्ञानी इत्यनेन पुनः तत्र आत्मनिष्ठत्वम् अस्ति इति कारणेन ज्ञानिना यत् क्रियते तद् आत्मनः अपि लक्षणं भवति इति कारणेन तत्र आत्मा अपि अकारयित अकर्ता इति उच्यते। अतः in the 19th श्लोक 19 श्लोके अस्माभिः ज्ञातम् आत्मा अकर्ता अभोक्ता इति। अत्र किम् उच्यते? आत्मा अकारयित अभोजयित इति अत्र उच्यते। So in the 19th shloka the atma doesn't do anything, doesn't enjoy anything or doesn't experience anything. Atra kim uchyate? Atma doesn't make anybody to do anything, or the atma doesn't make anybody to enjoy anything. So atma na karayita atma na bhojayita iti atra tatparyam. So here you can see a bigger vyakyanam. We are not going to touch upon this now because it has a lot of charcha going on here. I mean, charcha is it is related to the 5th chapter actually. In the 5th chapter there is a shloka called na kurvan na karyan iti navapure द्वारे स्थित्वा तत्र कश्चन श्लोकः विद्यते न कुर्वन् न कारयन् इति। सो तत्र किम् उच्यते? तत्रापि स एव विषयः न करोति न कारयति इति तत्र उच्यते। So he actually combines that shloka with this shloka and he explains it here in such a way that there are multiple things coming here actually. One, the basic thing, when you say the karayita or whenever you get the word like karoti karayita, the conversation starts like Bhagavad Gita asks you to, it gives importance in doing the action or in doing the duties. So that is what the Purva Paksha raises the question. But again, the Shankara actually rejects, saying that it is not asking you to perform the job, but rather it is more focused on removing your shoka and moha. So that's the tatparyam of Bhagavad Gita, not the encouraging you to perform the duty. Of course, it asks actually to perform. It actually encourages. I mean, it asks you to perform the duty, but that is not the tatparyam of entire Gita. The main tatparyam is to come out of shoka and moha. That's what he says in the below. And the other topic which he covers in the bottom is all the karma, the shastrokta karmani ani santi tani karma yoginam eva bhavanti tatra jnana yoginam tani karmani na avashyakani iti tatra agre uchyate. So a jnana yogi doesn't need to do all those karma. So he gets relieved from performing those duties. So that is what he tries to establish here.
In case if we get chance to discuss the fifth chapter, we'll talk about this particular section again there, yeah, as part of that shloka. So basically, the Tatparyam here is Atma Akarayita Abhojayita. So that's the Tatparyam of this shloka. Yeah, that is all for today. Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you like this video, please like and share this video with others. ಧನ್ಯವಾದः. ವಯಂ ಪುನಃ ಮಿಲಿಷ್ಯಾಮः.